वैष्णवी श्रूयते वा? आं श्रूयते महोदय। धन्यवादाः। इदानीं सम्यक् श्रूयते वा? आं महोदय, पूर्वमपि श्रुतं महोदय। अस्तु। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि आ इ उण् ऋ लृक् ए ओङ् ऐ औच् हयवरट् लण् यमगणनं जभञ् घडदश् जबगडदश् ख फ छ ठ त चटत कपै शशसर् हल् इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्र पाठः। चतुर्थोऽध्यायः। प्रथमः पादः। मनोर्जाता वै यतौ शुक् च मनोर्जाता वैयतौ शुक् च मनोर्जाता वैयतौ शुक् च अपत्यं पौत्र प्रभृति गोत्रम् अपत्यं पौत्र प्रभृति गोत्रम् अपत्यं पौत्र प्रभृति गोत्रम् जीवति तु वंश्ये युवा जीवति तु वंश्ये युवा जीवति तु वंश्ये युवा भ्रातरि च ज्यायसि भ्रातरि च ज्यायसि भ्रातरि च ज्यायसि वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वान्यस्मिन् सपिण्डे स्थविरतरे जीवति वृद्धस्य च पूजायाम् वृद्धस्य च पूजायां वृद्धस्य च पूजायां यूनश्च कुत्सायाम् यूनश्च कुत्सायां यूनश्च कुत्सायां जनपदशब्दात् क्षत्रियादै जनपदशब्दात् क्षत्रियादै जनपदशब्दात् क्षत्रियादै साल्वेयगान्धारिभ्याम् च साल्वेयगान्धारिभ्यां च साल्वेयगान्धारिभ्यां च द्वयैमगधकलिङ्गसूरमसादन् द्व्यै महोदय हा द्वैमगधकलिङ्गसूरमसादै द्व्यैमगधकलिङ्गसूरमसादन् द्व्यैमगधकलिङ्गसूरमसादन् वृद्धेत् कोसलाजादात् न्ययं वृद्धेत् कोसलाजादात् न्यं वृद्धेत् कोसलाजादान्यं वृद्धेत् कोसलाजादान्यं कुरुनादिभ्योऽन्यः कुरुनादिभ्योऽन्यः साल्वावयवप्रत्यग्रथ साल्वावयवप्रत्यग्रथ कलकूटाश्मकादीन् कलकूटाश्मकादीन् ते तद्राजाः
ते तद्राजाः ते तद्राजाः कम्बोजाल्लुक् कम्बोजाल्लुक् स्त्रियामवन्ति कुन्तिकुरुभ्यश्च स्त्रियामवन्ति कुन्तिकुरुभ्यश्च अतश्च अतश्च न प्राच्य भर्गादियौधेयादिभ्यः न प्राच्य भर्गादियौधेयादिभ्यः ज्ञाप्तिगौशिगौरादिवाहो दैवयज्ञिययोर्द्व्यचोर्महाकुलान् मनोर्जातौ षोडश ज्ञाब्दिगोषिगौरादिवाहो दैवयज्ञिययोर्द्व्यचो महाकुलान् मनोर्जातौ षोडश ज्ञाब्दिगोषिगौरादिवाहो दैवयज्ञिययोर्द्व्यचो महाकुलान् मनोर्जातौ षोडश एकनिमिषम् इति इति पाणिनि भवति वदतु इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे चतुर्थाध्याये प्रथमः पादः But last line, no, Nyap Digoho, it is given in the screen, but actually it is Nyap Dvigoho, because the sutra is Dvigoho. So it is Nyap Dvigoho. 21st sutra is Dvigoho. First is Nyap Pratipadikat Dvigoho, Shidgauradibhyascha. Then you have Va 41 Shidgauradibhyascha. 61 is Vahaha. Then you have Daivayagni Shochivrikshi Sutra. Then you have Yayiyoscha. Next Dvyachaha. After Yayiyoscha Dvyachaha. Then you have Mahakulad Daikhayo. That is 141 is Mahakulad. Next is Manorjata Manor Shubja. That's just now. And after that we have 16 sutras. So if you come to 18 is there now, 178. Actually Manorjatau. There is Manorjatau 61. 78. Manorjatau Shodasha. Why it is giving Shodasha? Should give Ashtadasha, no? Manorjatau. From Manorjatau 16 means you will get 166, 176, 178 is there. Manorjatau Ashtadasha. Why it is given Shodasha? I have to check. Okay, any number problem is there? We will have to check and resolve this. Looks like there is a printing mistake in Chaukamba book, and that has been followed here also. Let us check this. Okay, I will check and come back to you on this. But the point here is Nyap Dvigoho. It is not Digoho, it is Dvigoho. सम्यक् उक्तम्. इदानीं सर्वे ये केपि वक्तुम् इच्छन्ति कृपया हस्तं प्रसारयन्तु. तृतीयाध्यायमपि वक्तुं शक्यते, चतुर्थाध्यायमपि. श्रीराम करुणाकरन्. श्रीराम महोदय. नमस्कार महोदय. नमस्कारः.
अन्म्यूट् कृतवान्। तृतीयोऽध्याये प्रथमः पादे 1:40 महोदय, 20। अस्तु। विदान् कुर्वन् वित्तन्यतरस्याम् अभ्युत्सादयां प्रजनयाञ्चिकयां रमयाम् अकः पावयां क्रियाद्विदामक्रन्निति छन्दसि श्लीलुङि श्लेषि च चलैकबदात् अनिटः सह श्लिष आलिङ्गने नादृशः निसृदृ निसृदृ श्रुभ्यः कर्तरि चङ् विभाषाधीच्योः रूपेश्चन्दसि नोनयति ध्वनयत् येलयत् यर्दयतिभ्यः अस्यति भक्तिख्यातिभ्यो लिपिसि चिह्वश्च आत्मनेपदेष्पन्यतरस्यां पुषादिद्युदादृदितः परस्मैपदेषु सर्तिशास्तत्तिभ्यश्च गिरितो वा दृस्तम्बुं रुचुं लुचुग्लुचुग्लुञ्चुष्भिभ्यश्च कृमृद्रुभ्यश्छन्दसि चिन्ते पदः दीपजनबुधपूरितायित्यायिभ्योऽन्यतरस्याम् अचः कर्मकर्तरि दुःखश्च न रुद्धः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुके यक् कर्तरि शप् दिवादिभ्यश्यन् वा भ्राशभ्लाशभ्रमुक्रमुक्लमु त्रिसि त्रुटि लशः यशोनुपसर्गात् संयसश्च श्वादिभ्यश्नुः शुभश्च अक्षोण्यतरस्यां तनूकरणे तक्षः तुदादिभ्यश्शः रुधादिभ्यश्यन् तुदादिभ्यश्शः रुधादिभ्यश्नं रुधादिभ्यश्नं तनादिकृञ्ब्य उः दिन्विकृञ्जो रच क्रियादिभ्यश्ना। तावदेव महोदय। उत्तमं, धन्यवादाः। अन्ये केऽपि वक्तुम् इच्छन्ति कृपया हस्तं प्रसारयन्तु। सौरभ जी। राम राम राम। हाँ। तृतीय अध्याय प्रथम पाद फ्रॉम 121। अस्तु। युक्यञ्च पत्रे अमावस्य दन्यतरस्याम् छन्दसि निष्कर्य देवहूय प्रणीयो नीयोच्छिष्य मर्यस्तर्यध्वर्य खन्य खान्य देवयज्ञ पृक्ष्य प्रतिशिव्य ब्रह्मवाद्य भाव्यस्ताव्योपचाय प्रीडानि रिहलोर्ण्यत् ओरावश्यके आसूयुवपि रपि लपि त्रपि चमश्च आनाय्यो नित्ते प्राणयो सम्मतौ प्रणायो सम्मतौ पायसान्नाय निकाय धायाप्मान हविर् निवास सामिधेनिषु क्रतौ कुण्डपाय सामिधेनीषु निषु ओके पायसान्नाय निकाय धायाप्मान हविर्निवास सामिधेनिषु क्रतो कुण्डपाय सञ्चायो अग्नो परिचायोपचाय समूयाः चित्त्याग्निचित्ते च न्वोल्त्रिचौ नन्दिग्रहिपचादिभ्यो लुन्निनचः इगुपद्ज्ञाप्रीकिरकः आतश्चोपसर्गे पाघ्रात्माधेर्धृशशः अनुपसर्गा लिम्पविन्दधारि पारिवेद्युदेजि चेतिसातिसाहिभ्यश्च
ददाति ददात्योर्विभाषा ज्वलिति कसन्तेभ्यो नः स्याद्व्यधाश्रु संस्रवती न वसा व्रीहिलिह श्लिश्वश्च दुन्योरुनुपसर्गे विभाषा ग्रहः गेहे कः शिल्पिनिष्वन् गस्थकन् न्युच्च हश्च व्रीहिकालयोः रुसृण्वसमविहारे वुन् आशिषि च प्रत्ययो मुण्डविदान्दीपजनक्र्यादिभ्यो वद्ययुक्त्यञ्च स्याद्वदादश इति पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमपादः। उत्तमम्। थैंक यू, धन्यवादः। जानकी भगिनी। जानकी रामकृष्णन। नमस्ते महोदय। तृतीय अध्याय 21 लेन சொல்லலாம் இல்லையா? आम महोदय। 3:1:21 21 to 41 द्विगोः अपरिमाण विस्ताचित कंबलेभ्यो न तद्धित लुकी कांडान द्विगोः तृतीय अध्याय में द्वितीय व तृतीय अध्याय चतुर्थ சொல்றேன் சாரி மहोदय चतुर्थ சொல்றேனா சரி ஓகே நோ ப்ராப்ளம் இல்ல இல்ல நான் இது तृतीय சொல்றேன் मुंड मिश्ल श्लक्ष्ण लवण व्रत वस्त्र हलकल कृत तूस्तेभ्यो निच धातोरेकाचो हलादे क्रिया समविहारे यंग नित्यं कौटिल्ये गतौ लुपसद जभ दह दश गृह्भ्यो गृह्भ्यो भावगर्हायां सत्यापपाश रूप वीणातूल श्लोकसेना लोम त्वच वर्म वर्ण चूर्ण चुरादिभ्यो निच हेतुमति च कंड्वादिभ्यो यक गुपूधूप विच्छिपणिपनिभ्य आयः ऋतेर्यं कमेर्निंग आयादय आर्धधातुके वा सनाद्यन्ता धातवः स्यतासीलृटोः सिब्बहुलं लेटि कास् प्रत्ययात् अममन्त्रे लिटि कास् प्रत्ययात् कास् प्रत्ययादाममन्त्रे लिटि दाममन्त्रे कास् प्रत्ययादाममन्त्रे लिटि कास् प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतो अनृचः दयाया इजादेश्च गुरुमतो அந்த அன்றிச்சஹங்கிறது அதோட சேர்ந்துன்றோம் இஜாதேஷ்ச குருமதோ நிருச்சஹ इजादेश्च गुरुमतो नृचः नृच्छः इजादेश्च गुरुमतो नृच्छः दयाया सश्च उषविद जागृभ्यो अन्यतरस्यां धी भ्रूहुवां श्लुवच्च प्रीचानुर्प्रयुज्यते लिटि विन्दां कुर्वन्त्वित्य अन्यतरस्यां। वेरी गुड, धन्यवादः। धन्यवादः। अन्ये ये केऽपि हस्तं प्रसारितवन्तः? ईशु। राम श्रूयते महोदय? तृतीयाध्यायस्य
तृतीयाध्यायस्य प्रथमः पादः 121 to 141. वदतु। आरम्भं करोतु। आम्। युग्यं च पत्रे अमावस्यादन्यतरस्यां छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नीयोच्छुष्यमर्यस्तर्याद्धर्यखन्यखान्य देवयज्ञा पृच्छप्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपताय्य प्रणीनि विहलोण्यत ओरावश्यके आसुयुवपि लपित्रपि च पश्चात् आनाय्योन्नित्य प्रणाय्योस्सम्मतौ पायसान्नाय्यनिकाय्यधाय्यामानहविर्निवाससामिधेनीषु क्रतौ कुण्डपाय्यसञ्चाय्यौ अग्नौ परिचाय्योपचाय्य समूह्याः चित्यग्निचित्ये च न्वुल्त्रचौ नन्तिग्रहिपचादिभ्योऽल्युणिन्यचः इगुपधज्ञाप्रीकिरः कः आतश्चोपसर्गे पाघ्राध्माधेदृशः अनुपसर्गाल्लिम्पविन्दधारि पारिवेद्युदेजि चेति साति साहिभ्यश्च ददाति दधात्योर्विभाषा ज्वलिति कसन्तेभ्योऽणः स्याद्यधाश्रुसंरतीनवसावहृलिश्लिश्वसश्च। तावदेव महोदय। धन्यवादः। We will continue in the next class. चतुर्थाध्याय will continue in the next class. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः।